श्रीगुरुभ्यो नमः। श्रीदत्ताष्टकम्। ब्रह्मश्रीशहरस्वरूपमचलं लिङ्गं जगद्व्यापकं सत्त्वज्ञानमनन्तमक्षरमजं चान्तर्बहिर्व्यापकं स्वच्छन्दं सुगुणाश्रितं सदमलं सर्वेश्वरं शाश्वतं वन्देऽहं गुरुपूर्णबोधमनिशं श्रीदत्तयोगीश्वरं। विश्वस्यायतनं विराट्तनुभृतं वेदान्तसारं विदुः चन्द्रादित्यकृशानुनेत्रमनघं ज्योतिः परं जीवनम् उत्पत्तिस्थितिनाशनं जगदिदं चैतन्यबीजात्मकं वन्देऽहं गुरुपूर्णबोधमनिशं श्रीदत्तयोगीश्वरम्। शास्त्राकारमनेककाव्यरचना दीक्षोपमाङ्गीकृतं कालातीतमनादिसिद्धपरमं कर्पूरगौरोपमं निस्सीमं निगमादितं निधिपरं नेतीति निर्धारितं वन्देऽहं गुरुपूर्णबोधमनिशं श्रीदत्तयोगीश्वरम्। भूतानामधिदैवतं निजमहातत्त्वं पुराणं परं मूलस्थाननिवासिनं मुनिवरं मृत्युञ्जयं मुक्तिदं सर्वोपाधिविवर्जितं च विषयैः सर्वेन्द्रियैः स्वाधितं वन्देऽहं गुरुपूर्णबोधमनिशं श्रीदत्तयोगीश्वरम्। आदिव्याधिहरं नृणामतिशयं चारोग्यमायुःकरं सौभाग्यं सकलेप्सितार्थकरणं सम्पत्करं शोभनं कल्याणं कलिदुःखदोषशमनं कारुण्यपुण्येश्वरं वन्देऽहं गुरुपूर्णबोधमनिशं श्रीदत्तयोगीश्वरम्। आनन्दानन्दकर्ता त्रिभुवनगुरुः शुद्धसत्त्वप्रधानम् अज्ञानां ज्ञानदाता गणयति शयनं शुद्धसत्त्वप्रकाशं सोऽहं सर्वात्मत्वे जगदखिलपदं पूर्णबोधं पुराणं वन्देऽहं गुरुपूर्णबोधमनिशं श्रीदत्तयोगीश्वरम्। भक्तानामभयङ्करं भवभयक्लेशापहारं शुभं निर्विघ्नं निरुपद्रवं सुनियतं नित्योत्सवं निर्मलं शत्रोस्तामसहारिणं लघुनता तापत्रयोन्मूलनं वन्देऽहं गुरुपूर्णबोधमनिशं श्रीदत्तयोगीश्वरम्। सोऽहं हंसस्वगतवरपरं पूर्णमानन्दसाक्षी व्योमाकारं विशालं विभवप्रभवभूतमाद्यन्तसाक्षी ज्ञानं ज्ञानार्थसारम् अहमिह नियतम् अद्वितीयं वन्देऽहं गुरुपूर्णबोधमनिशं श्रीदत्तयोगीश्वरम्। जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयमहं भजे। अस्य श्रीदत्तात्रेयस्तोत्रमहामन्त्रस्य भगवान् नारदऋषिः, अनुष्टुप् छन्दः, श्रीगुरुदत्तात्रेयो देवता। श्रीगुरुदत्तात्रेयप्रसादसिद्ध्यर्थे स्तोत्रपारायणे विनियोगः। जगदुत्पत्तिकर्त्रे च स्थितिसंहारहेतवे भवपाशविमुक्ताय दत्तात्रेय नमोऽस्तु ते। जराजन्मविनाशाय देहशुद्धिकराय च दिगम्बरदयामूर्ते दत्तात्रेय नमोऽस्तु ते। कर्पूरकान्तिदेहाय ब्रह्ममूर्तिधराय च वेदशास्त्रपरिज्ञाय दत्तात्रेय नमोऽस्तु ते। ह्रस्वदीर्घकृशस्थूलनामगोत्रविवर्जितः। पञ्चभूतैकदीप्ताय दत्तात्रेय नमोऽस्तु ते। यज्ञभोक्त्रे च यज्ञाय यज्ञरूपधराय च। यज्ञप्रियाय सिद्धाय दत्तात्रेय नमोऽस्तु ते। आदौ ब्रह्मा हरिर्मध्येऽप्यन्ते देवः सदाशिवः। मूर्तित्रयस्वरूपाय दत्तात्रेय नमोऽस्तु ते। भोगालयाय भोगाय योगयोग्याय धारिणे। जितेन्द्रियजितज्ञाय दत्तात्रेय नमोऽस्तु ते। दिगम्बराय दिव्याय दिव्यरूपधराय च। सदोदितपरब्रह्म दत्तात्रेय नमोऽस्तु ते। जम्बूद्वीपे महाक्षेत्रे मातापुरनिवासिने। जयमानं सुतं देवं दत्तात्रेय नमोऽस्तु ते। भिक्षाटनं गृहे ग्रामे पात्रं हेममयं करे। नानास्वाद्यमयी भिक्षा दत्तात्रेय नमोऽस्तु ते। ब्रह्मज्ञानमयी मुद्रा वस्त्रमाकाशभूतले। प्रज्ञानघनबोधाय दत्तात्रेय नमोऽस्तु ते। अवधूत सदानन्द परब्रह्मस्वरूपिणे। विदेहदेहरूपाय दत्तात्रेय नमोऽस्तु ते। सत्यरूप सदाचार सत्यधर्मपरायण। सत्याश्रय परोक्षाय दत्तात्रेय नमोऽस्तु ते। शूलहस्तगदापाणे वनमाला सुकन्धरा। यज्ञसूत्रधर ब्रह्मन् दत्तात्रेय नमोऽस्तु ते। क्षराक्षरस्वरूपाय परात्परतराय च। दत्तमुक्तिपरस्तोत्र दत्तात्रेय नमोऽस्तु ते। दत्तविद्याय लक्ष्मीश दत्तस्यात्मस्वरूपिणे। गुणनिर्गुणरूपाय दत्तात्रेय नमोऽस्तु ते। शत्रुनाशकरं स्तोत्रं ज्ञानविज्ञानदायकं। सर्वपापप्रशमनं दत्तात्रेय नमोऽस्तु ते। इदं स्तोत्रं महद्दिव्यं दत्तप्रत्यक्षकारकं। दत्तात्रेयप्रसादेन नारदेन प्रकीर्तितम्। श्री दत्तनक्षत्रमालिका स्तोत्रम्। गोदावर्या महानद्या उत्तरे सिंहपर्वते। सुपुण्ये माहुरपुरे सर्वतीर्थसमन्विते। जिग्नेत्रेरनसूयायां प्रदोषे बुधवासरे। मार्गशीर्ष्यां महायोगी दत्तात्रेयो दिगम्बरः। मालां कुण्डीं च डमरुं शूलं शङ्खं सुदर्शनं। दधानः षड्भुजैष्ट्यात्मा योगमार्गप्रवर्तकः। भस्मोद्धूलितसर्वाङ्गो जटाजूटविराजितः। रुद्राक्षभूषिततनुः शाम्भवी मुद्रया युतः। भक्तानुग्रहकृन्नित्यं पापतापार्तिभञ्जनः। बालोन्मत्तपिशाचाभः स्मर्तृगामी दयानिधिः। यस्यास्ति माहुरे निद्रा निवासः सिंहपर्वते। प्रातः स्नानं च गङ्गायां ध्यानं गन्धर्वपत्तने। कुरुक्षेत्रे चाचमनं धूतपापेश्वरे तथा। विभूतिधारणं प्रातः सन्ध्या च करहाटके। कोलापुरेस्य भिक्षा च पाञ्चालेऽपि च भोजनम्। दिनगो विठ्ठलपुरे तुङ्गापानं दिने दिने। पुराणश्रवणं यस्य नरनारायणाश्रमे। विश्रामो सरदे सायं सन्ध्या पश्चिमसागरे। कार्तवीर्यार्जुनायादाद्योगर्धिमुभयीं प्रभुः। स्वात्मतत्त्वं च यदवे बहुगुर्वाप्तमुत्तमा। आन्वीक्षिकीमलर्काय प्रह्लादाय तगीयते। आयुराजाय च वरान् साध्येभ्यो मोक्षसाधनम्। मन्त्रांश्च विष्णुदत्ताय सोमकान्ताय कर्म च। स एवाविरभूद्भूयः पूर्वार्णवसमीपतः। भाद्रे मासि सिते पक्षे चतुर्थ्यां राजविप्रतः। सुमत्यां प्राक्सिन्धुतीरे रम्ये पीठापुरे वरे। य आचार्यव्यवहृत्ति प्रायश्चित्तोपदेशकृत्। निजाग्रजावन्धपङ्गु विलोक्य प्रव्रजन् सुधीः। माता पित्रोर्मुदे दृष्टिं गतिं ताभ्यामुपानयत्। महीं प्रदक्षिणीकृत्य गोकर्णे त्र्यब्दमावसन्। ततः कृष्णातटं प्राप्य मर्तुमाकां सपुत्रकां। निवर्त्य ब्राह्मणीं मन्दं प्रदोषं व्रतमादिशत्। तत्पुत्रं विबुधं कृत्वा तस्या जन्मान्तरे प्रभुः। पुत्रो भूत्वा नरहरिनामको देश उत्तरे। काञ्चने नगरेऽप्यम्बा मानयद्विपदो विभुः। मासि पौषे सिते पक्षे द्वितीयायां शनिर्दिने। जातमात्रोऽपि चोङ्कारं प्रपाठादापि मूकवत्। सप्ताब्दान् लीलया स्थित्वा नानाकौतुककृत्प्रभुः। उपनीतो पठद्वेदान् सप्तमे वत्सरे स्वयम्। आश्वास्य जननीं पुत्रद्वयदानेन बोधतः। काशीं गत्वा अष्टाङ्गयोगाभ्यासी कृष्णसरस्वतीं। कृत्वा गुरुं यतिर्भूत्वा वेदार्थान् सम्प्रकाश्य च। लुप्तसन्न्यासिधर्मं च तेने तुर्याश्रमं भुवि। मेरुं प्रदक्षिणीकृत्य शिष्यान् कृत्वापि भूरिशः। पितृभ्यां दर्शनं दत्त्वा द्विजं शूलरुजार्दितं। कृत्वा नामयमाश्वास्य सायं देवं महामतिम्। अब्दं स्थित्वा वैद्यनाथक्षेत्रे कृष्णातटे ततः। भिल्लवाट्यां चतुर्मासान् विभुर्गता ततोऽग्रतः। नृसिंहवाटिकाक्षेत्रे द्वादशाब्दान् वसन् सुधीः। तत्र स्थित्वापि गन्धर्वपुरं एत्यावसन्मठे। जीवयित्वा मृतान् दुग्ध्वा वन्ध्यां च महिषीं हरिः। विश्वरूपं दर्शयित्वा यतये विश्वनाटकः। बह्वीरमानुषिर्लीला कृत्वा गुप्तोऽपि तत्र च। य आस्ते भगवान् दत्तः सोऽस्मान् रक्षतु सर्वदा। या 27 श्लोकैः कृता नक्षत्रमालिका। तद्भक्तेभ्योऽर्पिता भक्ता भिन्न श्रीदत्ततुष्टये। द्वादश्यामाश्विने कृष्णे श्रीपादस्योत्सवो महान्। माघकृष्णे प्रतिपदी नरसिंहप्रभोस्तदाः। इति श्रीवासुदेवानन्दसरस्वती विरचिता नक्षत्रमालिकास्तोत्रम्। श्रीदत्तस्तवम्। दत्तात्रेयं महात्मानं वरदं भक्तवत्सलम्। प्रपन्नार्तिहरं वन्दे स्मर्तृगामी सनोऽवतु। दीनबन्धुं कृपासिन्धुं सर्वकारणकारणं। सर्वरक्षाकरं वन्दे स्मर्तृगामी सनोऽवतु। शरणागतदीनार्तपरित्राणपरायणं। नारायणं विभुं वन्दे स्मर्तृगामी सनोऽवतु। सर्वानर्थहरं देवं सर्वमङ्गलमङ्गलं। सर्वक्लेशहरं वन्दे स्मर्तृगामी सनोऽवतु। ब्रह्मण्यं धर्मतत्त्वज्ञं भक्तकीर्तिविवर्धनं। भक्ताभीष्टप्रदं वन्दे स्मर्तृगामी स नोऽवतु। शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसः तापप्रशमनं वन्दे स्मर्तृगामी स नोऽवतु। सर्वरोगप्रशमनं सर्वपीडानिवारणं विपदुद्धरणं वन्दे स्मर्तृगामी स नोऽवतु। जन्मसंसारबन्धघ्नं स्वरूपानन्ददायकं निःश्रेयसपदं वन्दे स्मर्तृगामी स नोऽवतु। जयलाभयशः कामः दातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमं प्रपठेत् सुकृती भवेत्। श्री दत्तात्रेय द्वादश नामावळि। ॐ महायोगिने नमः। ॐ प्रभुरीश्वराय नमः। ॐ त्रिमूर्तये नमः। ॐ ज्ञानसागराय नमः। ॐ ज्ञानविज्ञानाय नमः। ॐ सर्वमङ्गलाय नमः। ॐ पुण्डरीकाक्षाय नमः। ॐ देववल्लभाय नमः। ॐ नन्ददेवेशाय नमः। ॐ नन्ददायकाय नमः। ॐ महारुद्राय नमः। ॐ करुणाकराय नमः। श्री दत्तात्रेय शान्तिस्तोत्रम्। नमस्ते भगवान् देव दत्तात्रेय जगत्प्रभो सर्वबाधाप्रशमनं कुरु शान्तिं प्रयच्छ मे। अनसूयासुतश्रीशः जनपातकनाशना दिगम्बर नमो नित्यं तुभ्यं मे वरदो भव। भूतप्रेतपिशाचाद्याः यस्य स्मरणमात्रतः दूरादेव पलायन्ते दत्तात्रेयं नमामि तम्। यन्नामस्मरणाद्दैन्यं पापं तापं च नश्यति भीतग्रहार्तिदुःस्वप्नं दत्तात्रेयं नमामि तम्। दद्रुस्फोटककुष्ठादि महामारी विशूचिकाः नश्यन्त्यन्येऽपि रोगाश्च दत्तात्रेयं नमामि तम्। सङ्गजादेशकालोत्थाः तापत्रयसमुद्धिताः सङ्गजादेशकालोत्था तापत्रयसमुद्दिताः शाम्यन्ति यत्स्मरणतो दत्तात्रेयं नमामि तम्। सर्पवृश्चिकदष्टानां विषार्तानां विषार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामि तम्। त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नाम क्रूरभीतिघ्नं दत्तात्रेयं नमामि तम्। वैर्यादिकृतमन्त्रादि प्रयोगायस्य कीर्तनात् नश्यन्ति देहबाधाश्च दत्तात्रेयं नमामि तम्। यच्चिष्यस्मरणात् सद्यो गतनष्टादिलभ्यते यश्च मे सर्वतस्त्राता दत्तात्रेयं नमामि तम्। जयलाभयशः कामः दातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमं पठेद्दत्तप्रियो भवेत्। देवनाथ गुरो स्वामिन् देशिकस्वात्मनायका त्राहि त्राहि कृपासिन्धो पूर्णपारायणं कुरु। इति श्रीमत्परमहंसपरिव्राजकाचार्य श्रीमद् वासुदेवानन्दसरस्वती स्वामी विरचित दत्तात्रेय शान्तिस्तोत्रं सम्पूर्णम्। श्री दत्तात्रेय चतुर्दशनामस्तोत्रम्। वरदः कार्तवीर्यादि राजराज्यप्रदो नगः विश्वश्लाघ्यो अमिताचारो दत्तात्रेयो मुनीश्वरः पराशक्तिपदाश्लिष्टो योगानन्दः सदोन्मदः समस्तवैरितेजोहृत् परमामृतसागरः अनसूयागर्भरत्नं भोगमोक्षसुखप्रदः। नामान्येतानि देवस्य 14 जगद्गुरोः। हरेः दत्ताभिधानस्य जप्तव्यानि दिने दिने। इति श्रीदत्तात्रेयचतुर्दशनामस्तोत्रम्। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि।